शूलहलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ता जैर्दधतीं घनान्तविलसत् चीतां सुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भातिदैत्यार्तिनीम् ॐ क्लीं विशुरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां सचीपतेः त्रैलोक्यं यज्ञभागाश्च हता मधुबलाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैन्दवं कौवेरमधियाम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतुरवह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्या पराजिताः रताधिकारास्तिरसात्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संशरन्ति पराजितां तयास्माकं वरो दत्तो यथा पत्सुस्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जगमुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां रौद्रायै नमो नित्यायै गौर्यै धात्रै नमो नमः ज्योत्सनायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै पठतां वृद्ध्यै सिद्ध्यै कूर्मो नमो नमः नैऋत्यै भूगतां लक्ष्मै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यातै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति सप्तिदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्येति विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु सुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु ततं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृत्नामेतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः सुतासुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु जावतः या साम्प्रतं चोद्दतदैत्यतापितैरश्माभिरीसा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः विशुरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्यायौतो ये जाह्नव्यानुपनन्दना
सा ब्रवीत्तान् सुरान् सुर्भुर्भवद्भिः स्तूयते त्रका शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा स्तोत्रं ममैतत् क्रियते शुम्भदेत्य निराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्यस्याः पार्वत्या निष्पताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णाभूत सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं विभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्चावृत्त्यौ शुम्भनिशुम्भयोः दाभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काव्यास्ते स्त्रीमहाराजा भासयन्ती हिमाचलं नैव तादृक् क्वचिद् रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काव्यसौ देवी गृह्यतां चासुरेश्वरा स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्कृता साधु तिष्ठति दैत्येन्द्रा तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजास्वादीनि वै प्रभो त्रैलोक्ये द्विसमस्तानि साम्प्रतं भ्रान्तिते ग्रहे ऐरावता समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैव भोज्जैः सर्वाहयः विमानं हंस संयुक्तमेतस्तिस्त्रीतेङ्गणे रत्नभूतमिहानीतं यदा श्रीद्वेदशोद्भुतं निधिरेश महापद्मा समानीतो धनेश्वरात् किञ्जल्किनी ददौ चाभ्यर्माला ममलान पङ्कजान् छत्रं देवारुणं गेहे काञ्चनस्त्रावितिष्ठति तथायं चन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नामा शक्तिरीश त्वया हृता पासासलिलराज्यस्य भ्रातुस्तव परिग्रहे निशुम्भश्चाभिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यामग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः सतता चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचयान् मम तथा चाद्येति सम्प्रीता तथा कार्यं तया लघु तत्र गत्वा यत्रात्से शैलोद्देशेति शोभने स देवी तां तथा प्राह लक्ष्मणं मधुरया गिरा दूतो उवाच देवी दैत्येश्वरा शुम्भस्त्रैलोक्येश्वर परेश्वरः दूतोऽहं प्रेरितस्तेन त्वत्सकाशमिहागतः अभ्याहताज्ञा सर्वासु सह यदा देवयोनिषु निर्जिता किल दैत्यारीशयताः शरणुष्व तत् मम त्रैलोक्यमखिलं मम देवावसानुगाः यज्ञभागानहं सर्वानुपास्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हत्वा देवेन्द्रवाहनं क्षीरोदमनकोद्भूतमस्वरत्नं ममामरैः उच्चैः श्रवससंज्ञं तत्प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु ऋकेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहेमयं सा त्वमस्मानुपागच्छायतो रत्नभुजो वयं मां वाममानुजं वापि निशुम्भमुरुविक्रमं भजत्वं चञ्चलापाङ्गी रत्नभूता शिवैयतः परमैश्वर्यमतुलं प्राप्स्यते मत्परिग्रहात् एतद्बुद्ध्वा समालोच्य मत्परिग्रहतां प्रजा ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तः समर्पिता जगौ दुर्गा भगवती भद्रायै कार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्रा मिथ्या किं यद्वैतरत् त्रैलोक्याधिपति शुम्भो निशुम्भश्चातितादृशः किं त्वत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञा सा कृता पुरा यो मां जयति सङ्ग्रामे यो मे दर्पं विपोहति यो मे प्रतिफलो लोके समे वर्ता भविष्यति तदा गच्छति शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूतो उवाच अवलिप्तासि मैवं त्वं देवि भूहि ममाकृतः त्रैलोक्ये कः पुमांस्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा न वैयुधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्रीत्वमेकिका इन्द्राद्या सकला देवास्तस्थोर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयासति सम्मुखम् सात्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षण्यधूता गौरवामागमिष्यसि देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्वं गच्छ मयोक्तं ते यदेतत्सर्वमाद्रथा तदा चक्ष्वा सुरेन्द्राय युक्तं करोतु तत् ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये अथ पंचमोत्सवः जय जय श्री जगदम्बार्पणमस्तु सत्यासन्तु यजमानस्य कामः।